ফোনটা কাটছি আমি, হ্যাঁ। শ্রুয়তে বা नमस्कारः। श्रूयते वा? शब्द श्रूयते न? अस्तु। अस्तु, दृश्यते मन्ये। अस्तु, तर्हि प्रारम्भं कुर्मः। संस्कृत भारती उत्तरबंग माध्यमेन आयोजिता कथा निर्झरी इति कार्यक्रमे भवन्तां सर्वेषां हार्दिक स्वागतम्। ये ज्येष्ठजनाः इदानीं दर्शकरूपेण आसन् सन्ति, तान् प्रति मम नमस्कारः। नमस्कारः। सम्मतम्। मम नाम समीरवर्मणः। अहम उत्तरबंगप्रान्तस्य कूचबिहार इति जनपदस्य माथाभांगा इति नगरस्य संस्कृतभारत्याः कार्यकर्ता अस्मि। वैयक्तिकजीवने अहम एकस्य विद्यालयस्य शिक्षक रूपेण अस्मि। अद्य मम विषयस्य सारः अस्ति बुद्धि यस्य बलं तस्य। एकस्मिन् वने भासुरकः इति एकः सिंहः आसीत्। सः सिंहः अतीव शक्तिशाली आसीत्। सः प्रतिदिनम् एकं
पशुं खादति। अतः वनस्य सर्वाणां पशूनां मनसि भीतिः आगच्छति। अनन्तरम् एकः मृगः सिंहस्य समीपे गच्छति। मृगः सिंहं वदति, श्रीमान्, भवान् वनस्य राजा अस्ति। भवान् किमर्थं कष्टं करोति? वयं प्रतिदिनम् एकं पशुं प्रेषयामः। भवान् तां खादतु, अन्यान् कष्टं न ददातु। सिंहः वदति, तथैव अस्तु। अनन्तरं प्रतिदिनं सिंहस्य भोजनार्थम् एकं पशु सिंहस्य समीपे गच्छति। सिंहः तं खादति, अन्यान् पशून् कष्टं न ददाति। वने अन्ये सर्वे आनन्देन सञ्चरति। अनन्तरम् एकस्य शशकस्य वार आगच्छति। सः शशकः भयेन कष्टेन च सिंहं प्रति प्रस्थानं करोति। यदा सः गच्छति, तस्य मार्गे एकः कूपः आसीत्। सः शशकः कूपस्य समीपे गच्छति। तस्य उपरि उत्तिष्ठति। कूपजाले सः पश्यति। तस्मिन् समये सः स्वस्य प्रतिबिम्बं दृष्ट्वा एकम् उपायं चिन्तयति। अनन्तरं सः शशकः शनैः विलम्बेन सिंहस्य समीपे गच्छति। सिंहः शशकं पश्यति, क्रुद्धः भवति। सः सिंहः शशकं पृच्छति, भवान् विलम्बेन किमर्थम् आगतवान्? तदा शशकः वदति, श्रीमान्, मम अपराधः नास्ति। यदा अहं भवतः आहार्थं गृहतः निर्गच्छामि, तदा मार्गे एकः सिंहः मां पश्यति। सः वदति, भवान् कुत्र गच्छति? तस्मिन् समये अहं वदामि, अहम् आहार्थं प्रभुं प्रति गच्छामि। तदा अपरः सिंहः वदति, कुत्र भवतः प्रभुः? सः चौरसिंहः स्यात्, भवान् तम् आनयतु। अस्माकं मध्ये युद्धः भविष्यति। युद्धे यः जयलाभः करिष्यति, स एव त्यं खादिष्यति। तदा अतः अहं विलम्बेन भवतः समीपे आगतवान्। तदा
भासुरकः सिंहः वदति कुत्रः स सिंहः अहं तां मारयामि मां दर्शयतु एकवारं। तदा सः शशकः सिंहं नीत्वा कूपं निकषा गच्छति। शशकः कूपमध्ये दर्शयति। तस्मिन् समये सिंहः कूपस्य जले पश्यति। कूपजले स्वस्य प्रतिबिम्बं दृष्ट्वा सः क्रुद्धः भवति, गर्जनं करोति। यदा सः गर्जनं करोति तस्मिन् समये एव कूपतः अधिकतरः शब्दः निर्गच्छति। भासुरकः इति सिंहः चिन्तयति कूपस्य जले यः अस्ति सः मम शत्रु। एवं चिन्तयित्वा भासुरकः कूपस्य जले लम्फनं करोति। सः जले निमज्जितः भवति, निमग्नः भवति, अनन्तरं मृत्युः भवति। अनन्तरं वनस्य सर्वे पशवः शशकं नीत्वा आनन्देन उल्लासेन च वने सञ्चरन्ति। अतः उच्यते बुद्धिः यस्य बलं तस्य। अत्र सिंहः अस्ति, सिंहस्य बलः अधिकः अस्ति, शक्तिशाली अस्ति, परन्तु शशकः तस्य शरीरः क्षुद्रः अस्ति, परन्तु तस्य बुद्धिः आसीत्। तेन कारणेन तस्य जयलाभः अभवत्। अस्तु, एषा मम प्रथमा कथा। अनन्तरम् इतोपि एकः कथा अस्ति। कथायाः नाम काकस्य उपायः। तो किमस्ति, प्राचीनकाले एकः राजनगरः आसीत्। तस्मिन् नगरे एकः विशालः वटवृक्षः आसीत्। तस्मिन् वटवृक्षे एकः काकः तस्य पत्न्या सह सुखेन वसति, परन्तु तस्मिन् वृक्षे एकः कोठरा आसीत्। तत्र एक कृष्णसर्पः वसति। सः कृष्णसर्पः काकस्य शावकान् खादति। अतः काकः अतीव दुःखम् अनुभवति। अनन्तरं सः काकः तस्य मित्रस्य शृगालस्य समीपं गच्छति। सः काकः शृगालं वदति, भो मित्रो, मम एका समस्या भवति। शृगालः वदति, का समस्या? तदा काकः वदति, अहं यस्मिन् वृक्षे तिष्ठामि तस्मिन् वृक्षे एकः कृष्णसर्पः अपि वसति।
सः कृष्णसर्पो मम शावकान् खादति। तो अहं दुःखम् अनुभवामि, किन्तु अहं कृष्णसर्पं कथं मारयामि, एकम् उपायं वदतु। तदा श्रीगालः एकम् उपायं श्रीगालं समदं काकं वदति। काकः सन्तुष्टः जातः। अनन्तरं सः नगरं प्रति आगच्छति। तो तस्य आगमनसमये प्रासादस्य अन्तभागे रमणीयान् जलक्रीडा कुर्वन् सन्ति। तासां वस्त्राणि आभरणानि च सरोवरस्य सोपाने आसीत्। सः काकः किं करोति? सः काकः तत्र गच्छति, सरोवरस्य समीपे गच्छति। तासाम् एकं सुवर्णहारं नयति। अनन्तरम् उड्डयनं कृत्वा गृहं प्रति आगच्छति। परन्तु तस्मिन् समये एकः राजभटः तत् पश्यति। राजभटः किं करोति? सः काकं प्रति अनुसरणं करोति। काकस्य पश्चाद्भागे सः अपि गच्छति, जे काकः किं करिष्यति एवं पश्यति। तो काकः वृक्षे आगच्छति। कृष्णसर्पस्य कोठरे सः सुवर्णहारं पातयति। सः वृक्षात् दूरे अवस्थानं करोति। तो राजभटः तस्य पश्चाद्भागे अनुसरणं कृत्वा वृक्षं निकषा आगच्छति। राजभटः दूरतः दृष्टवान् यः काकः वृक्षस्य कोठरे सुवर्णहारं पातितवान्। तो तदा कृष्णसर्पोऽपि कोपेन बहिः आगच्छति। तस्मिन् समये राजभटः दण्डेन कृष्णसर्पं मारयति। तो कृष्णसर्पः मृत्युः अभवत्। अनन्तरं राजभटः सुवर्णहारं नीत्वा राजगृहं प्रति गच्छति। अनन्तरं काकः तस्य पत्न्या सह सुखेन जीवनयापनं करोति। अस्तु, एषा मम द्वितीया कथा आसीत्। अपरा एकः कथा अहं वदामि। एषा कथा अपि काकस्य कथा। यद्यपि भवन्तः अधिकः जानन्ति, तथापि अहं वदामि, शृण्वन्तु। एकः काकः आसीत्। ग्रीष्मकाले तस्य तृष्णार्तः जातः, परन्तु कुत्रापि सः काकः जलं न पश्यति। सः अधिकः तृष्णार्तः अस्ति। अत्र गच्छति, तत्र गच्छति, अन्यत्र गच्छति, कुत्रापि जलं न पश्यति। केवलं सः अन्वेषणं करोति, कुत्र जलमस्ति, कुत्र जलमस्ति एवं। तु
स इतोपि गच्छति। गत्वा स पश्यति एकः घटी। तो काकः चिन्तयति, अनन्तरं घटीं निकोषा गच्छति। स पश्यति घट्याः तलभागे किञ्चित् जलमस्ति। तो जलं कथं प्राप्स्यति? एवं स चिन्तयति। स चिन्तयित्वा स पश्यति घटीं निकोषः शिलाखण्डः अस्ति। तो अनन्तरं स शिलाखण्डान् आनयति, घटीमध्ये पातयति, आनयति पातयति, आनयति पातयति। एवं कृत्वा घट्याः तलदेशे जलः आसीत्, तद् जलं किञ्चित् उपरि भागे आगच्छति। अनन्तरं स्वकाकः स्वजालं पीत्वा आनन्देन गच्छति। अस्तु, तो मम कथायाः विषयः समाप्तः। इदानीम् अहम् एकां प्रेरणादायिनी कथां वदामि। तदनन्तरं मम विषयः समाप्तः भविष्यति। पुराकाले बङ्गदेशे एकवारं दुर्भिक्ष अभवत्। तो कुत्रापि खाद्यद्रव्यं नासीत्। जनाः सम्यक् रूपेण भोजनं कर्तुं न शक्नुवन्ति। बहवः जनाः मृत्युवरणं कृतवन्तः। एतादृशं दृश्यम् आसीत्। तो तस्मिन् समये ईश्वरचन्द्र विद्यासागरः एकवारं वर्धमानं गच्छति। तस्य गमनसमये मार्गे एकः लघु किशोरः तस्य समीपे आगच्छति। वदति, महोदय एकं रूपकं ददातु। तो विद्यासागर वदति, भवान् किमर्थं रूपकं, भवतः किमर्थं रूपकम् आवश्यकं? तदा स बालकः वदति, महोदय मम गृहे मम माता अस्ति, मम पिता अस्ति, इदानीमपि सः भोजनं न कृतवान्, अतः एकं रूपकम् आवश्यकम्। तो विद्यासागरः वदति, यदि अहं पञ्चरूप्यकाणि ददामि तर्हि भवान् किं करिष्यति? तो किशोरः लघुबालः वदति, रूपकत्रयं भोजननिमित्तं व्ययं करोमि, रूपकद्वयं मम मातुः हस्ते ददामि। तो इतोपि अनन्तरं विद्यासागरः वदति, यदि अहं 10 रूप्यकाणि ददामि तर्हि भवान् किं करिष्यति? तो तदा लघुबालः केवलं पश्यति एवं चिन्तयति, महोदय मां न ददाति, केवलं वदति। सः निराशः भवति। इतोपि विद्यासागरः वदति, यदि अहं 30 रूप्यकाणि ददामि तर्हि भवान् किं करिष्यति? एवं कृत्वा अनन्तरं वारं वारं सः वदति,
अनन्तरं विद्यासागरः उक्तवान् यदि अहं 70 रूप्यकाणि ददामि तर्हि भवान् किं करिष्यति? तो किञ्चित् लघुबालः निराशः भवति, सः चिन्तयति महोदय केवलं वदति। तो एवं कृत्वा उक्तवान्। तदनन्तरं विद्यासागरः 100 रूप्यकाणि दत्तवान्। तो 5 वर्षात् अनन्तरं पुनः विद्यासागरः एकवारं पुनः वर्धमानं गच्छति। तो तस्मिन् समये तस्य पश्चाद्भागे एकः लघु बालः न सः किञ्चित् किशोरः आगच्छति, विद्यासागरम् आह्वयति, महोदय महोदय तिष्ठतु तिष्ठतु। तस्मिन् समये विद्यासागरः तत्र तिष्ठति, सः किशोरः आगच्छति। तो विद्यासागर किशोरं प्रति पश्यति, किशोरं न जानाति। तो किशोरः विद्यासागरं वदति, महोदय मां विस्मृतवान्, भवान् मां न जानाति? तो विद्यासागर वदति, न, अहं पूर्वे कदापि भवन्तं न दृष्टवान्। तो विद्यासागर एवं वदति। अनन्तरं सः किशोरः विद्यासागरं वदति, भवान् कृपया अत्र आगच्छतु, तो विद्यासागर वदति, अहं न गच्छामि। एवं तदा लघुबालः वदति, किशोरः वदति, महोदय पूर्वे 5 वर्षपूर्वात् भवान् अस्मिन् मार्गे गतवान्, तस्मिन् समये अहम् एकं रूपकं भोजनार्थं भवतः समीपे प्रार्थितवान्। ओ तस्मिन् भवान् वारं उक्तवान्, अहं 5 रूप्यकाणि ददामि, भवान् किं करिष्यति? अहं 10 रूप्यकाणि ददामि, भवान् किं करिष्यति? अनन्तरं 100 रूप्यकाणि दत्तवान्। तो तदा विद्यासागरः ज्ञातवान् सः लघुबालः आसीत्, इदानीं सः किशोरः। तदा विद्यासागरः लघुबालां प्रति गच्छति। तो लघुबाला इत्युक्ते सः किशोरः तां नीत्वा किञ्चित् गच्छति, विद्यासागरं दर्शयति जे एषः मम आपणः। विद्यासागरः पश्यति, आपणः। तदा किशोरः वदति, महोदय भवान् यानि रूप्यकाणि दत्तवान्, अहं तेषु किञ्चित् भोजनार्थं व्ययं कृतवान्, किञ्चित् दत्त्वा मम मातुः हस्ते दत्तवान्, किञ्चित् व्ययं कृतवान्, किञ्चित् नीत्वा अहम् आपणः निर्मितवान्। पूर्वे एषः आपणः लघु आसीत्, इदानीं बृहद् अस्ति। तो विद्यासागरः आनन्दः अनुभवं करोति। अनन्तरं सः विद्यासागरः ततः गच्छति। तो कथायाः विषयः अस्ति, भवान् यदि सत्पात्रे दानं करिष्यति तर्हि अवश्यम् एव तस्य फलमपि प्राप्स्यति इति। अस्तु, नमस्कारः। मम विषयः समाप्तः जातः, अतः अहं विरमामि।